पवित्रेण विदर्शने पुनन्तु मां देवादनं पुनन्त मानवादियः पुनन्त विश्वायवः जातवेदा पवित्रवात् पवित्रेण पुनाहि मां यज्ञेन एव लिप्यते पवित्रमर्षिषे अग्निविदतमन्तरा ब्रह्मतेन पुरीमहे औभाभ्यां देवात्मविदः पवित्रेण समेन च विदं ब्रह्मान् पुरीमहे वैश्वदेवी पुनतिदेव्यागाते यच्छर्वभिष्टर्वभीतभृष्टा दयामरन्तर्जातमध्यस गायत्रस्यामपतयरयीनां वश्चनररश्मविमा पुनात वाता प्राणेन शिरमयभो द्यवापृथिविपयतपयभिः विदावार्यज्ञयमा पुरुषां बृहद्भिस्सवितर्तृभिः देवमन्मभिः आज्ञदक्ष पुनाहि मां येन देवा पुनता येनापदिव्यं गता येन दिव्येन ब्रह्मणा इदं ब्रह्मा पुरीमहे या पावमाने अस्यति ऋषिभिः सम्पुतगुं रसम् बोधमस्तादि सदितं मातरिष्वनः पावमानेय अन्यति ऋषिभिस्सम्पुतरसं तस्मै सरस्वति दुहां चिरगं सर्वे मदोदकं पावमानेश्वस्यायनिः सुदुपैपयसति ऋषिभिस्सम्पुतरसः स्वामिदरुमिदं येन देवा पवित्रेण आत्मानं वदते सदा तेन शस्त्रधारेण भावमन्यः पुनन्तु मां प्रजापत्यं वरिष्ठं तथा ध्यानागम्भिरन्मयं तेन ब्रह्मा विदोवयं गौतं ब्रह्मा पुनीमहे ऐन्द्राग्निते सहमा पुनातो सोमस्वस्थभरतमिच्छाः यमराजा प्रविधामे पुनातो जातभेदमोचयञ्च पुनात आं भगवत्सरम् Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama. Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Krishna Sahasraswatam Mana Indra Mana Deva Sadevo Mana Adavada Jataveda Manam Vesa Hela
वसन्यभारत्वम्नः ब्राह्मिमन्या अभिभूत्य च Krishna